श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीमैत्रेयी कात्यायनी सहित श्रीयाज्ञवल्क्यगुरुचरणारविन्दाभ्यां नमो नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ओम् अथ भृगवो नमो नारायणाय पप्रच्छयाज्ञवल्क्य श्रीसूर्यनारायणाय समरथग्गं सानन्दो याज्ञवल्क्यमभीष्टमयातयामग्गं चतुर्विंशतित्यष्टानि महाविद्यानि सदवथ बृहदारण्य अग्निष्टोम अतिरात्र वाजपेय पौण्डरीक राजसूय अश्वमेधजैनग्गं षट्कृतवेन शिक्षा कल्पो व्याकरणं निरुक्तं छन्दो ज्योतिषमीमांसा धर्मशास्त्र परिशिष्टानि श्रौतगृह्य सूत्र वेदान्त महाभाष्य महाशान्ति महासौरगाणापत्य शाक्तेय शैव वैष्णव श्रीरामत्रयोदश गोपालत्वात्रिगौ संहद्वादश महामन्त्राणि देवत्रोपनिर्णय षट्शास्त्राणि सूर्योपदेशेन गायत्रीयेन वा तुर्यं वायवशात् अष्टाशीतिसहस्रमुनिपरिवेष्टतया भगवान् श्री सूर्यलोकं जयति एवं वेद। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम्।